అందరికీ నమస్కారం ఓం శ్రీ గణేశాయ నమ నారద మహర్షి చేసిన శ్రీ సంకటనాశన గణేశ స్తోత్రం ఈ స్తోత్రాన్ని ప్రతిరోజు పఠించటం వలన గణపతి అనుగ్రహంతో మన జీవితంలో సంకటాలు తొలగిపోతాయి అని చెప్తారు శ్రీ సంకటనాశన గణేశ స్తోత్రం नारद उवाच प्रणं यशिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुःकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनं नाम गणेशस्तोत्रं सम्पूर्णम् धन्यवादं